हरि ओम। गंगे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कुरुद्रगया गंगा प्रवासे कृष्ण एतानि पुण्यतीर्थानि आरक्षितकाल भवन्तं विष्णोर्विष्णु अद्य पुण्यानि फाल्गुन कृष्ण पञ्चम्यामस पञ्चम्यति प्रियं स्मरन् मां च क्षेत्रस्य विक्रय लब्धरूप्यकम् मङ्गलात् सोमनाथस्य वासुरभ्य समागत चित्रा कन्यागते श्रीचन्द्रमस्य के च कुम्भके शिवरामादहमद्य प्राप्तधनमपि मम प्राप्नोमीति यदाशा तद्य पूर्णतास्तु वै। गौतम गोत्रवंशस्य कैलासलोचनात्मका दुर्गा प्रसादमासाद्य कनकेश्वर कृपया कनकेशबुद्धिसभ्या विठ्ठलस्वामिनस्तथा करिषेऽहमभिषेक चारन्त्रिकं प्रियं च प्रियं जगन्नाथ सदेवश्री हरिहरात्मको गुरु श्याम सुन्दर विश्वम्भराभ्यं च वंशधारका जय दाशरथि नारायणेशान श्रीकरदा माधवांशी सुता वैद्य गोपी वासुश्च पितर श्रीकृष्ण राम नृसिंहो भीम कैलासधर्मत विघ्नेश्वर पितृभ्रता सदैव सुवदा प्रिया काम्येऽहं सर्वथा मत्यं मातृपितृकुलाय च वैकुण्ठवासिनो सन्तु दातॄणां पितरोऽपि च श्रीरामात्मजधीराजो मोहन विजयात्मक श्रीमीरा गर्भजा सर्वे भाग्यश्रियारुणा जया सञ्जयेन च सन्तोषे नोङ्कार स्वस्वराजताम् अरुणा सञ्जनीभ्यं च सतीशो सन्ध्यात्मका किशोरच्छाययाश्रित्य बाणश्रीभाग्यशौनका धनश्रीचोदयकन्त श्रीराजार्जुनश्रुतिशुचिः राजतामाद्यरूपेण सुखसौभाग्यभागिन प्रीतिरानिलसत्प्रेम कुसुमाथर्वसन्मति मम मम तामालिगुडि च सुरेश मुरली प्रिय गजानन शिवपुत्रे नानीता मातृरूपिणी श्रीरामदासरामेण ललितात्मकसज्जना सर्वेषामस्तु कल्याणं पितॄणामपि सर्वथा वैकुण्ठे वसति नित्यं काम्येऽहं मनसा प्रियं भरद्वाजीय गोत्रेण प्रशान्तरञ्जिता शृणु सुधांशु शेखर शिव मस्तु कल्याणममृतं विद्याधनिश्च कर्मखे त्रिस्तु प्रवेशशुकरम्। अथ ग्रहावकर्य चन्द्रमहाग्रहाधिपतेः श्रीकृष्णचन्द्रस्य अष्टकम्। महानीलमेघातिभव्यं सुहासं शिव ब्रह्मदेवदेवी संस्तुतं च रामामन्दिरं देवनन्दपदाहं भजे राधिकावल्लभं कृष्णचन्द्रं रसं वेदवेदन्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवधं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभकृष्णचन्द्रं यशोदादिसंलालितं पूर्णकामं दृशोरञ्जनं प्राकृतस्वरूपं दिनान्त्यसमायकमेकान्तभक्ति भजे राधिकावल्लभं कृष्णचन्द्रं कृपादृष्टिसम्पातसिक्तस्वप्नं तदन्तस्थितस्वीय सम्यग्दसारम्। पुनस्तत्र तै सत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रं। गृहे गोपिकाभिर्धृते चौर्यकाले तदात्मो सन्निखित्य दुग्धं च लन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रं चलत्कौस्तवव्याप्तवक्ष्य प्रदेशं महावैजयन्तीलसत्पादयुग्मं सुकस्तूरिकादिक्तभालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रं गवां दोहोने दृष्टराधामुखाब्जं तदीय तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नं तान् मानसिकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम्। अधः कृष्णचन्द्राष्टकं प्रेमयुक्त पठेत् कृष्णसने सन्निध्यमाप्नोति नित्यं कलौ यशः संसारदुःखातिरिक्तं प्रयात्येव विष्णोः पदं निर्भयं तत्। इति श्री रघुनाथ प्रभु विरचित श्री कृष्णचन्द्राष्टकम्। श्री चन्द्रस्तोत्रम्। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च तमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। योगानां योगकर्ता तं निशानाथ निशाकरः संवत्सराणां मासानां ऋतूनां तुस्तथैव च ग्रहाणां च तमेकोऽसि सौम्य सोमकरः प्रभु। औषधिपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वाज दिवारात्रो बद्धः चेतो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजो राजो महापुण्यस्तारापति विशेषतः औषधीनां च यो राजा स सोम प्रियतां मम। इति चन्द्रस्तोत्रम्। हरि ओम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं रश्मिकान्तं कमलनयनं योगिर्विजानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। नीलाचलनिवास नित्याय परमात्मने बलभद्र सुभद्रनाथाय नमो नमः। ओम नमस्ते महामाया श्री पीठे स्वरूपजते शंकरदाहस्ते महालक्ष्मी नमस्ते नमस्ते गरुडारूढे कोलासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमोस्तुते। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। हरि ओम्। त्वमेव माता पिता त्वमेव त्वमेव बन्धुः त्वमेव त्वमेव विद्याद्रोणं त्वमेव त्वमेव सर्वं मम देवदेव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग्यं। श्रीलक्ष्मीसिंहार्पणमस्तु। ओं श्रीलक्ष्मीसिंहार्पणमस्तु। ओं स विश्वप्रभाय नमो नमः। ओं विश्वगर्भाय नमो नमः। ओं विश्वगर्भाय नमो नमः। सर्वेषां हितं पूर्तिः भवतु। सर्वे सुखेन तिष्ठन्तु। यथा शिवपात्रेण प्रदत्त धनराशिं बुद्धेश्वर मन्दिर निर्माणार्थे यथा विनियोगः भवेत् तथैव कृपा गुरु प्रभु श्री लक्ष्मीसिंहाय नमो नमः। श्री गुरुचरणाभ्यां नमो नमः। ॐ उग्रं वीरं हरवतामकं नृसिंहं विषाणवदं नमामि। सप्तमखिलगुणसिंहाय नमो नमः। ॐ श्री लक्ष्मीसिंहाय नमो नमः। यत्मया कृतं तत्सर्वं श्रीलक्ष्मीसिंहार्पणमस्तु। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं प्रभारोगमे मृत्युमुखमामृतं नमो नमः नमो नमः। ॐ नमो नमः नमो नमः। ॐ उग्रब्रह्मणर्वातामकं नृसिंहं विषाणवदं नमामि। ॐ सप्तमखिलगुणसिंहाय नमो नमः। श्रीगुरुचरणाभ्यां नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमो नमः। श्री गुरुचरणाभ्यां नमो नमः। श्री गुरुचरणाभ्यां नमो नमः। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव त्वमेव मातापिता त्वमेव त्वमेव बन्धुसखा त्वमेव त्वमेव विद्याद्रोण त्वमेव त्वमेव सर्वं मम देवदेव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग्। श्लोकं अर्पणमस्तु।